श्री गणेशाय नमः। श्री आदित्य हृदय स्तोत्रम्। ॐ अस्य श्री आदित्य हृदय स्तोत्रमन्त्रस्य श्री अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्री आदित्य हृदय भूतो भगवान् ब्रह्मा देवता। ॐ बीजं रश्मिमतिरीति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकं निरस्ताशेषविघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ॐ अगस्त्य ऋषये नमः शिरसि, अनुष्टुप् छन्दसि नमः मुखे, आदित्य हृदय भूत ब्रह्म देवताय नमः हृदि, ॐ बीजाय नमः गुह्ये, ॐ रश्मिमतै शक्तै नमः पादयो, ॐ तत्सवितुरित्यादि गायत्री कीलकाय नमः नाभौ, विनियोगाय नमः सर्वांगे अथ करन्यासः। ॐ रश्मिमते अंगुष्ठाभ्यां नमः। ॐ समुद्यते तर्जनीभ्यां नमः। ॐ देवासुरनमस्कृताय मध्यमाभ्यां नमः। ॐ विवस्वते अनामिकाभ्यां नमः। ॐ भास्कराय कनिष्ठिकाभ्यां नमः। ॐ भुवनेश्वराय करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिषडन्यासः। ॐ रश्मिमते हृदयाय नमः। ॐ समुद्यति शिरसे स्वाहा। ॐ देवासुरनमस्कृताय शिखायै वषट्। ॐ विवस्वते कवचाय हुं। ॐ भास्कराय नेत्रत्रयाय वषट्। ॐ भुवनेश्वराय अस्त्राय फट्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैः समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतै दिनाधिपतै नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमोग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यदिव्यकवचस्तोत्रम्। ॐ अस्य श्री सूर्यनारायणदिव्यकवचस्तोत्रमहामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता सोमबीजां ह्रां शक्तिः यां कीलकां श्रीसूर्यनारायणप्रसादसिद्ध्यर्थे जपे विनियोगः। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु उक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युम्मणिर्मे कटिं पातु गुह्यां मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनस्सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। श्री आदित्य द्वादशनाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः शमी भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैः समागम्य दृष्टुमभ्यागतो रणम् उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः पितरो वशवो साध्या ह्यशनो मरुतो मनुः वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः ज्योतिर्गणानां पतै दिनाधिपतै नमः जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्येष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। पूजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन्निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीसूर्यदिव्यकवचस्तोत्रम्। ॐ अस्य श्री सूर्यनारायणदिव्यकवचस्तोत्रमहामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता सोमबीजां ह्रां शक्तिः यां कीलकां श्रीसूर्यनारायणप्रसादसिद्ध्यर्थे जपे विनियोगः। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युम्मणिर्मे कटिं पातु गुह्यां मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। श्री आदित्य द्वादशनाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। शमी भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशो षष्ठां चैव त्रिलोचनः। सप्तमं हरिदश्वस्य अष्टमं तु विभावसुः। नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैः समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यम् अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जय भद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तवत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामः सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावण प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यदिव्यकवचस्तोत्रम्। ॐ अस्य श्री सूर्यनारायणदिव्यकवचस्तोत्रमहामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता सोमबीजां ह्रां शक्तिः यां कीलकां श्रीसूर्यनारायणप्रसादसिद्ध्यर्थे जपे विनियोगः। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलो त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युम्मणिर्मे कटिं पातु गुह्यां मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। श्री आदित्य द्वादशनाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। शमी भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैः समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यां सनातनां येन सर्वान् नरीन् वत्स समरे विजयस्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतै दिनाधिपतै नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमोग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तवत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामः सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्रीसूर्यदिव्यकवचस्तोत्रम्। ॐ अस्य श्री सूर्यनारायणदिव्यकवचस्तोत्रमहामन्त्रस्य हिरण्यगर्भ ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सोमबीजां ह्रां शक्तिः, यां कीलकां श्रीसूर्यनारायणप्रसादसिद्ध्यर्थे जपे विनियोगः। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः, कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्, नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः, मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः, पातु मे हृदयं पूषा वक्षः पातु तमोहरः, कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः, द्युम्मणिर्मे कटिं पातु गुह्यां मे अब्जबान्धवः, पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः, चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः, जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः, सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः, सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः, अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः, आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः, सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः, तापत्रयविहीनः सर्वसिद्धिमवाप्नुयात्, संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्, शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः, सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्, आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्, अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः, एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्, पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। श्री आदित्य द्वादशनामि स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः, शमी भवतु सुप्रीतः पञ्चहस्तो दिवाकरः, आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः, सप्तमं हरिदश्वस्य अष्टमं तु विभावसुः, नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं, रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं, दैवतैः समागम्य दृष्टुमभ्यागतो रणम्, उपागम्याब्रवीद्राममगस्तो भगवांस्तदा, राम राम महाबाहो शृणु गुह्यं सनातनं, येन सर्वान् नरीन् वत्स समरे विजयस्यसि, आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं, जयावहं जपे नित्यं अक्षयं परमं शिवं, सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं, चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं, रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं, पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं, सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वह्नि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः। धनवृष्टिरपामित्रो विन्दवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः। ज्योतिर्गणानां पतै दिनाधिपतै नमः। जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे। नाशयत्तेष वैभूतां तदेव सृजति प्रभुः। पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधि तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति। श्री सूर्यदिव्यकवच स्तोत्रम्। ॐ अस्य श्री सूर्यनारायण दिव्यकवच स्तोत्र महामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोमबीजां ह्रां शक्तिः यां कीलकां श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलो त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युम्मणिर्मे कटिं पातु गुह्यां मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। श्री आदित्य द्वादश नाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। शमी भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैः समागम्य दृष्टुमभ्यागतो रणम्। उपागम्याब्रवीद्राममगस्तो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपे नित्यं अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूज्यस्व विश्वस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवो साध्या ह्यशनो मरुतो मनुः। वायुर्वहनि प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वस्ता मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखियजुः श्यामपारगः धनवृष्टिरपामित्रो विन्दवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरै पश्चिमायाद्रै नमः ज्योतिर्गणानां पतै दिनाधिपतै नमः जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचे लोकसाक्षिणे नाशयत्तेष वैभूतां तदैव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलचैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव। ओजस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा तदागस्तो जगाम च यथा गतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामस्सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य बत्वा तु परं हर्षमवाप्नुवान्। तिराचम्य शुचिर्भूता धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवात्। अथ रविरवदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीसूर्यदिव्यकवचस्तोत्रम्। ॐ अस्य श्री सूर्यनारायण दिव्यकवचस्तोत्रमहामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता सोमबीजां यां शक्तिः यां कीलकां श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलो त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु उक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युम्मणिर्मे कटिं पातु गुह्यां मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेषु बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। श्री आदित्य द्वादशनाम स्तोत्रम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः। शमी भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वस्य अष्टमं तु विभावसुः। नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति।